संस्कृत ईपीजी पाठशालायां भवतां सर्वेषां स्वागतम् अस्ति। अहमस्मि डॉक्टर सुमन कुमार झा। अहं श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्य साहित्य विभागे सहायकाचार्य पदे कार्यरतोऽस्मि। अद्य संस्कृत ईपीजी पाठशालायां नाट्यशास्त्रस्य सप्तमाध्यायमधिकृत्य व्याख्यानं करोमि। व्याख्यानेऽस्मिन् भावस्वरूप विमर्शः भावव्यञ्जकता चेति विषयो सम्मिलितो स्तः। संस्कृत काव्यशास्त्रस्य नाट्यशास्त्रस्य प्रारम्भः वैदिक कालादेव मन्यते। यद्यपि वेदेषु संस्कृत काव्यशास्त्रस्य नाट्यशास्त्रस्य च बीजानि प्राप्यन्ते, तथापि संस्कृत काव्यशास्त्रस्य नाट्यशास्त्रस्य प्रप्रथमः समुपलभ्यमानः ग्रन्थः नाट्यशास्त्रम् एव। ग्रन्थेऽस्मिन् 37 अध्यायाः सन्ति। भरतमुनि विरचितं नाट्यशास्त्रं साहित्यशास्त्रस्य प्रप्रथमः ग्रन्थः इति विदुषां मतम्। तत्र ग्रन्थेऽस्मिन् षष्ठाध्याये रसस्वरूपस्य रसभेदानां च वर्णनं प्राप्यते। पुनः सप्तमाध्याये भावानां विशिष्टं विवेचनं प्राप्यते। तत्र षष्ठाध्याये एव भरतनिरूपितं यत् प्रसिद्धं रससूत्रं विद्यते, विभावानुभाव व्यभिचारि संयोगाद् रसनिष्पत्तिः, तत् रससूत्रमपि प्राप्यते। तस्मिन् रससूत्रे नैकानि व्याख्यानानि प्राप्यन्ते। तत्सर्वं षष्ठाध्याये भरतमुनिना प्रतिपादितम्। सप्तमाध्याये सर्वप्रथमं भावस्वरूपं, स्थायी भावानां स्वरूपम् उदाहरणं च, सात्विक भावानां स्वरूपम् उदाहरणं च, पुनः व्यभिचारी भावानां स्वरूपम् उदाहरणं चेति विषयाः सम्मिलिताः सन्ति। पाठेऽस्मिन् भवन्तः रसभावयोः सम्बन्धविषये, भावानां स्वरूपविषये, तत्र स्थायी भावस्य किं विधं स्वरूपं, व्यभिचारी भावस्य किं स्वरूपं, सात्विक भावस्य किं स्वरूपं, भावस्य किं स्वरूपं, अथ च एतेषां सर्वेषां भावानां के भेदाः, के प्रभेदाः सन्ति, तेषां सर्वेषां भेदानां प्रभेदानां च वर्णनं पाठेऽस्मिन् भवन्तः पठिष्यन्ति इति। अथ नाट्यशास्त्रं। भरतमुनि विरचितं नाट्यशास्त्रं न केवलं संस्कृत समीक्षाशास्त्रस्य सर्वप्रथमो मूलश्च ग्रन्थो, अपितु समग्र भारतीय कलायाः अपि प्रधानो ग्रन्थो वर्तते। ग्रन्थेऽस्मिन् साहित्यशास्त्रस्य षट् सिद्धान्तेषु सर्वप्रथमो रससिद्धान्तः प्रवर्तितः। यद्यपि रूपकनिरूपणीयं भरतः रसाधिकारिकं नन्दिकेश्वरः इति राजशेखरवचनात् रसस्य आधिकारिकाचार्यो नन्दिकेश्वरः आसीत् इति ज्ञायते, परं नन्दिकेश्वरस्य रसविषयकग्रन्थस्य अनुपलभ्यमानत्वात् नाट्यशास्त्रमेव प्रप्रथमः प्रामाणिकश्च ग्रन्थः इति विदुषाम् अभिमतम्। तत्र रूपकनिरूपणं रसस्वरूपनिरूपणं च प्राप्यते। तस्मिन्नेव ग्रन्थे रस भाव विभावानुभाव व्यभिचारी स्थायी सात्विक भावादीनां यत् प्रामाणिको विस्तृतश्च विचारो लभ्यते, तमेव अनुसृत्य परवर्तिनः सर्वे आचार्याः रसभावादीनां विचारम् अकुर्वन्। भरत एव सर्वप्रथमं प्रत्यपादयत् यत् काव्ये प्रमुखं तत्त्वं रसः एव भवति। तेनोक्तं न हि रसादृते कश्चित् अर्थः प्रवर्तते इति, स च विभावानुभाव व्यभिचारी संयोगात् निष्पद्यते। उत्तरवर्तिनः आचार्याः भरतनाट्यशास्त्रम् एवाश्रित्य काव्यशास्त्र विषय ग्रन्थानां रचनाम् अकुर्वन्। यद्यपि ग्रन्थेऽस्मिन् रस भावाभिनय धर्मी वृत्ति प्रवृत्ति सिद्धि स्वर वाद्य गान रंगादयो अनेके विषयाः विवेचिताः, तथापि
तत्र रसभावयोः सविशेषं निरूपणं तयोः प्राधान्यं निर्धारयति। यथा च उक्तं भरतेन रसाभावा हि अभिनयाः धर्मे वृत्ति प्रवृत्तयः सिद्धिः स्वरास्तथा तोद्यं ज्ञानं रंगश्च संग्रहः इति। वर्तमान समये समुपलभ्यमाने ग्रन्थेऽस्मिन् 33 अध्यायाः 5,000 संख्या परिमिताश्च श्लोकाः सन्ति। तदरिक्तं गद्यभागोऽपि प्रचुररूपेण प्राप्यते। इदानीं रसभावयोः सम्बन्धः। नाट्यशास्त्रस्य षष्ठाध्याये भरतमुनिना रसभावयोर्मध्ये कीदृशः सम्बन्धो अभिप्रेतः इत्यस्य विस्तरेण विचारः कृतः। तत्र सम्बन्धेऽस्मिन् पक्षत्रयम् उपस्थापितं तेन, यथा किं रसेभ्यो भावानाम् अभिनिर्वृत्तिर्भवति इति प्रथमः पक्षः, उत आहु भावेभ्यो रसानाम् इति द्वितीयः पक्षः। केषाञ्चिन् मतं परस्पर सम्बन्धादेद् येषाम् अभिनिर्वृत्तिर् इति तृतीयः पक्षः। अत्र च उच्यते भरतमुनिना यद् भावेभ्यो रसानां निष्पत्तिः न तु रसेभ्यो भावानाम् अभिनिर्वृत्तिः। अथ च रसभावयोः परस्पर सम्बन्धेन रस निष्पत्तिर् इत्यपि पक्षो नोचितः। यथा च उक्तं तेन तन्न कस्मात् दृश्यते हि भावेभ्यो रसानाम् अभिनिर्वृत्तिर् न तु रसेभ्यो भावानाम् अभिनिर्वृत्तिरिति। भवन्ति चात्र श्लोकाः नानाभिनय संबद्धान् भावयन्ति रसानिमान् यस्मात् तस्मादमी भावा विज्ञेया नाट्ययोक्तृभे। नाना द्रव्येर बहुविधेर व्यञ्जनं भाव्यते यथा एवं भावा भावयन्ति रसान् अभिनयैः सह। न भावहीनोऽस्ति रसो न भावो रसवर्जितः परस्पर कृता सिद्धे तयोरभिनये भवेत्। व्यञ्जनौषधि संयोगो यथा अन्नं स्वादुतां नयेत् एवं भावा रसाश्चैव भावयन्ति परस्परम्। यथा बीजात् भवेद् वृक्षो वृक्षात् पुष्पं फलं यथा तथा मूलं रसाः सर्वे तेभ्यो भावा व्यवस्थिताः। अभिनव गुप्त पादाचार्येनापि अभिनव भारती टीकायां भावेभ्यो रस निष्पत्तिः इति अयमेव पक्षः सिद्धांत पक्ष रूपेण स्वीकृतः। भावा रसान् भावयन्ति निष्पादयन्ति च रसापि भावान् भावयन्ति। भरतमुनेः कथनम् अस्ति यत् रसो भावहीनो न भवति न च भावो रसहीनो भवति। भावा रसान् भावयन्ति रसा भावेभ्यो भाव्यन्ते अतो भावाः कथ्यन्ते। इत्थं भरतानुसारेण भावेभ्यो रस निष्पत्तिर् इति। वस्तुतो भावः साधनं रसश्च साध्यः। भावेन विना रसानुभूतिः असंभवा अकल्पनीया च। प्रायशः सर्वे आचार्याः भावेभ्यो रसानाम् अभिनिर्वृत्तिर् इति स्वीकुर्वन्ति। इदानीं भाव स्वरूप विमर्शः। नाट्यशास्त्रस्य सप्तमोऽध्यायो भावाध्याय नाम्ना ज्ञायते। अध्यायेऽस्मिन् सर्वप्रथमं भावस्वरूपं प्रतिपादितं भरतमुनिना। अनन्तरं विभावानुभाव संचारी सात्विक स्थायी भावाः सलक्षण भेद प्रभेद सहिताः निरूपिताः तत्र। यथा च उच्यते तेन भावानिदानीं व्याख्यास्यामः। अत्राह भावा इति कस्मात् किं भवन्ति इति भावाः किं वा भावयन्ति इति भावाः। वस्तुतो भरतेन भावस्य शास्त्रीयं स्वरूपं निरूपितम्। एते किमर्थं भावाः कथ्यन्ते? किम एते भावाः स्थिताः भवन्ति अथवा भावनं कुर्वन्ति? अतएव भावाः कथ्यन्ते। भावो अयं वर्तते यत् किम एते चित्तवृत्ति रूपेण अवस्थितत्वात् भावाः कथ्यन्ते अथवा वाचिकाद्यभिनयैः काव्यार्थान् भावयन्ति अतएव भावाः कथ्यन्ते। अत्र च उच्यते तेन वागंगसत्तोपेतान् काव्यार्थान् भावयन्ति इति भावा इति। वस्तुतः ये काव्यार्थान् भावयन्ति ते भावाः कथ्यन्ते। रस एव काव्यार्थः। काव्ये निहितानां पदार्थानां पर्यवसानं रसेषु एव जायते अतो रस एव काव्यार्थः इति। दशरूपकारो धनंजयः कथयति सुख दुःखादिकैर्भावैः भावः तद्भाव भावनम्। तत्रैव अवलोक टीकायां धनिकेन उक्तं यत्तु रसान् भावयन् भावः इति
कवेर अंतर्गतम भावम भावयन भावः इति च तद अभिनय काव्ययोः प्रवर्तमानस्य भाव शब्दस्य प्रवृत्ति निमित्त कथनम इति। अर्थात यो रसान भावयति उतवा कवेर अंतर्गतम भावम भावयति स भावः। काव्य नाट्ययोः प्रवृत्तस्य भाव शब्दस्य द्विधा व्युत्पत्तिर्जायते। काव्ये प्रयुक्तस्य भाव शब्दस्य व्युत्पत्तिर्भवति भावयतीति। लोके यो भाव शब्दः स तु भवतीति व्युत्पत्त्या ज्ञायते। वस्तुतो नानाभिनय संबद्धान रसान् भावयन्ति अथ च सामाजिकैः रसानुभूतिः क्रियते तस्माद् भावाः कथ्यन्ते। संदर्भेऽस्मिन् अभिनवगुप्ताचार्यस्य कथनं वर्तते वयं तु ब्रूमः भाव शब्देन तावत् चित्तवृत्ति विशेषाः एव विवक्षिताः तथा च एकोनपञ्चाशता भावैः इत्यादौ तान् एव उपसंहरिष्यति। तेषां तु योग्यतावसाद् यथा योगं स्थायी संचारी विभावानुभावानुभाव रूपता संभवति। अभिनव भारती सप्तमोऽध्यायः। सत्यमपि भावाः चित्तवृत्ति रूपेण प्राणिमात्रेषु विद्यमानाः सन्ति। तत्र काश्चित् स्थायी चित्तवृत्तयः भवन्ति काश्चित् च अस्थायी चित्तवृत्तयः। स्थायी चित्तवृत्तयः सहृदय हृदये संस्कार रूपे विद्यमानाः तिष्ठन्ति। सर्वप्रथमं भाव शब्दस्य व्युत्पत्तिः भरत मुनिना प्रस्तुता। यथा च भू इति करणे धातुः तथा च भावितं वासितं कृतम् इति अनर्थान्तरम्। लोके अपि च प्रसिद्धम् अहो हि अनेन गन्धेन रसेन वा सर्वमेव भावितम् इति तच्च व्याप्त्यर्थम्। भाव शब्दः भूधातोः करणार्थे घञ् प्रत्यये सति निर्मीयते। अतो भावः वासितं कृतम् इति समानार्थकाः सन्ति। लोके प्रसिद्धिर्वर्तते यद् अहो अनेन गन्धेन रसेन वा सर्वमेव भावितं सुवासितं वा वर्तते। अत्र भावितम् इत्यस्यार्थो परिव्याप्तिरस्ति अर्थात् भाव शब्दो व्याप्त्यर्थं धारयति। अत्र च उच्यते अभिनवगुप्तपादाचार्येण कोह कवतैर्वा कवनीयं काव्यं तत्र च पदार्थवाक्यार्थो रसेषु एव पर्यवस्यते इति असाधारण्यात् प्राधान्याच्च काव्यस्यार्थाः रसाः अर्थ्यन्ते प्राधान्येन इत्यर्थाः न तु अर्थशब्दो अविधेयवाची स्वशब्दान् अविधेयत्वं न हि रसादीनां ध्वनिकारादिभिर्दर्शितम्। एवं काव्यार्थान् रसान् भावयन्ति स्थायी व्यभिचारी कलापेनैव हि आस्वाद्यो अलौकिकार्थो निर्वर्तते। पूर्वं हि स्थाय्यादिकम् अवगच्छन्ति ततः सर्वसाधारणतया आस्वादयन्ति। तेन पूर्वावगम गोचरीभूतः सन् उत्तरभूमिका भागिनः आस्वादकस्य भावको निष्पादकः उच्यते इति। अत्र वागादयः शब्दाः तत् कर्मसु प्रयुक्ताः सन्ति अर्थात् वाक् शब्दो वाण्याः कर्मणि अंग शब्दो अंगस्य कर्मणि सत्व शब्दश्च सत्व कर्मणि प्रयुक्ताः भवन्ति। अतो वर्णनात्मना वाचिकेन सन्निवेश बलनादिना आंगिकेन तथा आत्मनो अंतर्भूत बाह्यगत सात्विकेनोपेतान् काव्यार्थं भावयन्ति तस्मात् ते भावाः कथ्यन्ते। अर्थात सामाजिक जनमपि स्वचित्त व्यापन द्वारेण व्याप्नुवन्ति भावयन्ति च सामाजिकात्मानम् इति भावाः। संदर्भेऽस्मिन् नाट्यशास्त्रस्य सप्तमाध्याये श्लोकाः अपि प्राप्यन्ते। यथा च विभावेनाहृतो यो अर्थो हि अनुभावैस्तु गम्यते वागंगसत्त्वाभिनयैः सह भाव इति संगितः। वागंगमुखरागेण सत्त्वेनाभिनयेन च कवेर अंतर्गतं भावं भावयन् भाव उच्यते। भावात्मकाभिनय दृष्ट्या अत्र भाव शब्दो वर्णितः। यो अर्थो विभावेन निष्पादितः अनुभावेन वाचिकांगिक सात्विकाभिनयैश्च गम्यते अर्थात् प्रतीयते स भावः कथ्यते। अपि च वाचिक आंगिक मुखराग सात्विकाभिनयैः कवि हृदयगतं भावम् अभिव्यज्यमानेनापि भावः कथ्यते। इत्थं स्पष्टं यत् भावाः एकतः
कवि हृदये सन्निहितं भावं भावयन्ति अपरतश्च सहृदयानां चेतो भावयन्ति इति सुभाषितं कुर्वन्ति। काव्ये वर्णिताः भावाः सहृदयानां चेतांसि भावयन्ति सुभाषितं कुर्वन्ति अनन्तरं च सामाजिकैः रसानुभूतिः क्रियते। भावस्य लक्षण निरूपण प्रसंगे शारदातनयस्य विचारोऽपि श्लाघनीयः। तेनोक्तं भाव प्रकाशन ग्रंथस्य प्रथमे अधिकारे भावः स्याद भावनं भूतिर अथ भावयतीति वा, अर्थात अनुकार्यस्य रामादेः सुख दुःखादि भावैः सामाजिक हृदयस्थ भावानां भावनमेव भावः कथ्यते। पुनः भावस्य द्विधा व्युत्पत्तिः क्रियते। भूतिः भावयतीति वा, अर्थात भवनम इति भूतिः भावयतीति वा तात्पर्यमस्ति यद् भवति तद् भावः अथवा यो भावयति स भावः। तत्र प्रथमे भूधातोः आशयो भवति स्थितिः सत्ता, द्वितीये आशयो भवति व्यापनोति। तत्र शारदातनयेन विशिष्टार्थेन सह पंचधा भावभेदाः क्रियन्ते। यथा पदार्थो वा क्रिया सत्ता विकारो मानसो अथवा विभावाश्चानुभावाश्च स्थायिनो व्यभिचारिणः सात्विकाश्चेति कथ्यन्ते भावभेदाश्च पंचधा। पदार्थ क्रिया सत्ता विकार मानस भेदात् पंचधा भवन्ति भावाः। तत्र विभावो नाम पदार्थः ये पदार्थान् विभावयन्ति ते विभावाः। अनुभावो नाम क्रिया विभावितार्थानुभूतिरनुभावः कथ्यते। सत्ता नाम स्थायी भावः, विकारो नाम व्यभिचारी भावः, मानसो नाम सात्विक भावः। इत्थं चित्त वृत्ति विशेष एव भावः एते भावाः रसन योग्यान चित्त वृत्ति विशेषान भावयन्ति गमयन्ति बोधयन्ति बुद्धि विषयान प्रापयन्ति सामाजिकान। भावोऽयं वर्तते यद् अभिनयैः सह रसान भावितत्वात् एते भावाः कथ्यन्ते। इयं चित्त वृत्ति रूपा वासना स्थायी रूपेण सामाजिकेषु विद्यमाना भवति। अभिनय बलाद् इयं वासना भावितं भूत्वा रस रूपेण प्रतीति योग्या भवति, अर्थात भावन व्यापारेण भावानां रस रूपेण प्रतीतिर्जायते। इदानीं विभाव स्वरूपं भाव निरूपणानन्तरं विभावं निरूपयति। नाट्यशास्त्रस्य षष्ठाध्याये विभावानुभव व्यभिचारी संयोगाद् रस निष्पत्तिः इति रससूत्रं प्रतिपादितं भरतमुनिना। सूत्रेऽस्मिन् विभावानुभव व्यभिचारी शब्दाः समागताः। अतो जिज्ञासा समुत्पद्यते यद् एते विभावादयः के सन्ति, किंच एतेषां स्वरूपमिति। अतो अत्र तेषां विभावादीनां क्रमशः निरूपणं क्रियते। कोऽयं विभावः इत्यत्र उच्यते भरतेन। अथ विभाव इति कस्मात् उच्यते विभावो विज्ञानार्थः। विभावः कारणं निमित्तं हेतुरिति पर्यायः। विभाव्यते अनेन वागंग सत्वाभिनया इत्यतो विभावः यथा विभावितं विज्ञातम् इति अनर्थान्तरम्। अत्र च श्लोकः बहवो अर्थाः विभाव्यन्ते वागंगाभिनयाश्रया अनेन यस्मात् तेनायं विभाव इति संगितः। अर्थात विभाव शब्दस्यार्थोऽस्ति विज्ञानम्। विभावः कारणं निमित्तं हेतुरिति पर्यायवाचिनः शब्दाः सन्ति। अनेन कायिक वाचिक सात्विकाभिनयाः विभाव्यन्ते विज्ञायन्ते अतो विभावः कथ्यते। विभावेन वाचिकांगिकाभिनयास्त्रिताः नैके पदार्थाः विभाव्यन्ते, अर्थात नैकेषां भावानाम् अवबोधो जायते अतो विभावः कथ्यते। स च विभावः स्थायी भावानाम् अभिव्यक्तो कारणं भवति। विभावमेवाश्रित्य वाचिकम् आंगिकं सात्विकं चाभिनयः प्रवर्तते। स च विभावः द्विविधः, आलम्बन विभावः उद्दीपन विभावश्च। यम अवलंब्य रसानुभूतिर्जायते स आलम्बन विभावः कथ्यते। नायक नायिकादीनि पात्राणि हि आलम्बन विभावाः उच्यन्ते, यतः तेषाम् आलम्बनेनैव रसोद्गमो भवति। स्थायी भावस्य उद्दीपका विभावा उद्दीपन विभावाः प्रोच्यन्ते। उद्दीपन विभावे नायक नायिकादि पात्राणां चेष्टादयः तथा
देश कालोद्यान चंद्रोदय सूर्योदय गिरी सरिद अरण्य वसंतादयो अंतर्भवन्ति। आलम्बन विभावैर उद्बुद्धः स्थायी भावः उद्दीपन विभावैर उद्दीप्तो भवति। दश रूपकारेण धनंजयेन विभाव लक्षणम इत्थम क्रियते। ज्ञायमानतया तस्य विभावो भावपोषकृत आलम्बनोद्दीपनत्व प्रभेदेन सच द्विधा। अर्थात यो हि चंद्रोदयादिर विभाव्यमानः सन् स्थायिनं भावं रसतया पुष्णाति स विभाव इति। विश्वनाथाचार्येनापि निरूपितं साहित्य दर्पणे रत्याद्युद्बोधकालोके विभावाः काव्यनाट्ययोः आलम्बनोद्दीपनाख्यो तस्य भेदा बुभौ स्मृतौ। वस्तुतः विभावो नाम पदार्थः। ये पदार्थान् विभावयन्ति ते विभावाः। विभावोऽयं संज्ञा विशिष्टः। यतः हि विभावाः रत्यादि स्थायी भावान् आस्वाद्य योग्यान् कुर्वन्ति इति विभावादि संज्ञा च विभावनादि व्यापार योग्यात्। तदयथा वासना रूपतयाति सूक्ष्म रूपेण अवस्थितान् रत्यादीन् स्थायिनः विभावयन्ति आस्वाद्य योग्यतामनयन्ति इति विभावाः। वागादयो अभिनया येषां स्थायी व्यभिचारिणां ते वागाद्यभिनय सहिता विभाव्यन्ते विशिष्टतया ज्ञायन्ते ये ते विभावाः इति। इदानीम् अनुभावः। विभावस्य स्वरूप निरूपणानन्तरं नाट्यशास्त्रस्य सप्तमे अध्याये अनुभावम् इत्थं निरूपयति। अथानुभावः इति कस्मात् उच्यते अनुभाव्यते अनेन वागंग सत्वकृतोभिनय इति। अत्र श्लोकः वागंगाभिनयेनेह यतस्त्वर्थो अनुभाव्यते शाखांगोपांग संयुक्तस्तु अनुभावः ततः स्मृतः। कारणांतरं यथा कार्याणि समुत्पद्यन्ते तथैव विभावानन्तरम् अनुभावाः संजायन्ते। अनुपश्चात् भवन्ति इति अनुभावाः। विभावैः स्थायी भावानाम् उद्बोधनोद्दीपनानन्तरं विभिन्न व्यापार रूपाः मनोभावनाः प्रकटिताः भवन्ति। अर्थात् अनेन वाचिकांगिक सात्विकाभिनया अनुभाव्यन्ते अनुभूति योग्याः भवन्ति अतो अनुभावः कथ्यते। अभिनय दृष्ट्या अनुभावो विशिष्टः। विभावं प्रति आश्रये योऽपि भावो अभिनयेनाभिव्यज्यते तस्य भावनं साक्षात्कारः प्रतीतिर्वा अनुभावैर्जायते। इत्थम् अनुभावाः वाचिकांगिक सात्विकाभिनयान्तर्गतं नानाविधाः चेष्टाः व्यापाराश्चैव सन्ति। एतासां चेष्टानाम् अनुभावनं सहृदय हृदयेषु जायमानत्वात् अनुभावाः कथ्यन्ते। भरतस्य अयमेवाभिप्रायो वर्तते। रसरूपकारस्तु अनुभावो विकारस्तु भाव संसूचनात्मकः इति प्रतिपादयति। विश्वनाथानुसारं कारणरूपैर्विभावैः उद्बुद्धानां रत्यादि भावानां प्रकाशकानि कार्याणि काव्येषु नाट्येषु च अनुभावाः कथ्यन्ते। यथा उद्बुद्धैः कारणैः स्वैः स्वैः बहिर्भावं प्रकाशयन् लोके यः कार्यरूपः सो अनुभावः काव्यनाट्ययोः। अनुभूयमानत्वादपि एतानि कार्याणि अनुभावपदवाच्यानि भवन्ति। अनुभावाः रत्यादीन् अनुभव विषयी कुर्वन्ति। यथा रत्यादीन् स्थायिनः अनुभव विषयी कुर्वन्ति इति अनुभावाः। कटाक्ष भुजाक्षेपादयो अनुभावाः सन्ति। अनुभावो नाम क्रिया। विभावितार्थानुभूतिरनुभावः कथ्यते। हृदयगत रत्यादि भाव मात्रो भ्रू विक्षेप कटाक्ष वीक्षणादि विकारः कार्यत्वाद अनुमापयन् अनुभावः इति उच्यते। सच अनुभावः चतुर्विधः स्वीक्रियते आचार्यैः। चित्तारंभः, वागारंभः, गात्रारंभः, बुद्ध्यारंभश्च। पुनः एतेषां भेदोपभेदापि नाट्यशास्त्री ग्रंथेषु आचार्यैः क्रियन्ते। इदानीं विभावानुभावयोः लोक स्वभावानुगतत्वम्। नाट्यशास्त्रम् अनुसृत्य विभावानुभाव संयुक्ताः भवन्ति भावाः। अतो भावानां लक्षणं तयारीत्येव करणीयम्। अर्थात् भावानां विभावानुभाव संयुक्तानामेव लक्षण निदर्शनानि प्रदर्शनीयानि। तदा हि येषां भावानां सिद्धिर्भवति तत्र विभावानुभावो
लोके प्रसिद्धो स्तः एते विभावानुभावाः यथा लोके दृश्यन्ते तथैव नाट्येष्वपि दृश्यन्ते। अतः नाट्य प्रदर्शने विभावानुभावो लोक स्वभावानुरूपावेव भवतः। अतः तयोः पृथक् लक्षणं नोच्यते। अन्ये ये च 49 भावाः सन्ति तेषामेव लक्षणम् उपस्थाप्यते। वस्तुतः विभावानुभावो भावेषु न परिगण्यते यथा च उच्यते अभिनव गुप्त पादाचार्येण अभिनव भारती टीकायाम्। वयं तु ब्रूमः भाव शब्देन तावत् चित्तवृत्ति विशेषाः एव विवक्षिताः तथा च 49 भावः इत्यादौ तान् एव उपसंहरिष्यति। तेषां तु योग्यतावसाद् यथा योगम स्थायी संचारी विभावानुभाव रूपता संभवति। ये तु एते ऋतुमाल्यादयो विभावाः बाह्याश्च वाष्प प्रभृतयो अनुभावाः एकांत जड़ स्वभावाः ते न भाव शब्द व्यपदेश्याः इति अभिनव भारती टीका 7मोऽध्यायः। अतः तयोः लोक स्वभावत्वात् लोकादेवाव अवगंतव्यो यथा चोच्यते भरतेन एवं ते विभावानुभाव संयुक्ता भावा इति व्याख्याताः। अतो हि येषां भावानां सिद्धिर्भवति तस्माद् येषां भावानां विभावानुभाव संयुक्तानां लक्षण निदर्शनान्य अभिव्याख्यास्यामः। तत्र विभावानुभावो लोक प्रसिद्धो लोक स्वभावानुगतत्वाच्च तयोः लक्षणं नोच्यते अति प्रसंग निर्वृत्त्यर्थम्। भवति चात्र श्लोकः लोक स्वभाव संसिद्धा लोक यात्रानुगामिनः अनुभावा विभावाश्च ज्ञेयास्तु अभिनये बुधेः। अर्थात विद्वद्भिः अभिनय प्रसंगे लोक स्वभाव सिद्धाः लोक व्यवहारानुगामिनो विभावानुभावा लोकेनैव ज्ञेयाः। अत्र इदं निर्णीतं यत् विभावानुभाव संयुक्ता एव भावाः भवन्ति अर्थात् तयोः भावेन सह अनिवार्य संबन्धः। एभिर्विभावानुभावैः सामाजिकानां हृदयेषु भावानां सिद्धिर्भवति परम् इदम् अभिनये भवति न तु लोकजीवने। इत्थं प्रस्तुत विवेचनेन स्पष्टं भवति यत् लोकजीवनस्य भावाः काव्येषु कथम् आस्वादनयोग्याः भवन्ति किंच विभावानुभावाः बाह्या अपि रस प्रसंगे लोक स्वभावानुरूपाः एव भवन्ति। लोके यथा व्यवहारो भवति तदेव व्यवहारम् अनुसरन्ति। अतो नाट्य प्रदर्शने अपि आलम्बनोद्दीपन रूप विभावाः नयनोन मिलन प्रभृतयो अनुभावाः लोकानुसारिणः एव भवन्ति। अर्थात विभावानुभावाः यथा लोके दृश्यन्ते तथैव नाट्ये अपि दृश्यन्ते इति। इदानीं भावभेदाः। नाट्यशास्त्रस्य 7मे अध्याये भावानां संख्या 49 सन्ति इति प्रतिपादितं भरतमुनिना। भवन्ति च 49 संख्या भावानां। तेषु 49 भावेषु 8 अस्थायी भावाः 33 व्यभिचारिणो भावाः 8 च सात्विक भावाः भवन्ति। एभ्यो भावेभ्यः सामान्य गुणयोगेन सामाजिकेषु रसानुभूतिर्जायते। सामान्य गुणयोगस्यार्थो अस्ति विशिष्ट भावान् व्यक्ति विशेष भावान् च साधारणीकरणस्य भूमौ प्रतिष्ठापनम्। इत्थं साधारणीकृतभिः विभावादिभिः सामाजिकानां हृदयेषु रसानुभूतिर्जायते यथा च उक्तं भरतमुनिना। तत्र 8 भावाः स्थायिनः 33 व्यभिचारिणः 8 सात्विका इति भेदाः। एवं एते काव्य रसाभिव्यक्ति हेतवः 49 भावाः प्रति अवगन्तव्याः। एभ्यश्च सामान्य गुणयोगेन रसाः निष्पद्यन्ते। तत्र कदाचित् इयं जिज्ञासा जायते यत् किमर्थम् 8 एव स्थायी भावाः तत्र तु 9 अस्थायी भावाः वक्तव्याः इति। तत्र निर्वेद शान्तरसस्थायी भावः अस्ति। केचन आचार्याः शान्तरसस्थायी भावं सममपि स्वीकुर्वन्ति। परं निर्वेद स्थायी भावस्य वर्णनं 33
व्यभिचारी भावेषु एव आगच्छति। अतः तत्र 49 भावानां या संख्या अस्ति सा संख्या पूर्वतः एव निर्धारिताः सन्ति इति। सा संख्या पूर्वतः एव निर्धारिता अस्ति। अत्र श्लोकः यो अर्थो हृदय संवादी तस्य भावो रसोद्भवः शरीरं व्याप्यते तेन शुष्कं काष्ठमिवाग्निना। अर्थात यो अर्थो उतवा विषय वस्तु चित्तम अभिव्यापनोति तस्य भावो रस निष्पत्तेः कारणं विद्यते। यथा शुष्के काष्ठे अग्नि तत्त्वस्य विद्यमानत्वे अपि तद बाह्याग्नि संस्पर्शेन प्रज्वलितं भवति तथैव प्रेक्षक हृदये विद्यमानोऽपि भावो अभिनयैः भाव्यते स हृदयस्य चित्तम् अपि व्याप्यते। इत्थं भरतमते कविः लोकचरितस्य साधारणीकृत रूपेणोद्भावनं करोति नटश्च कवि हृदयगतं भावम् अभिव्यनक्ति प्रकाशयति च तथा प्रेक्षकस्य चित्तवृत्तिं भावयित्वा रसानुभूतये रूपम् उद्घाटयति इति। इत्थं नाट्यशास्त्रस्य सप्तमाध्याये भरतमुनिना भावस्वरूपं प्रतिपादितम्। तत्र सर्वप्रथमं भावस्य किं लक्षणं किं च स्वरूपम् इति निरूपितम्। अथ च अनेन साकम् एव रसभावयोः सम्बन्धः कथं प्रवर्तते सामाजिकैः रसानुभूतिः कथं क्रियते एतदपि तत्र प्रतिपादितम्। अस्मिन्नेव क्रमे सर्वप्रथम विभावस्य किं स्वरूपं विभावस्य किं लक्षणं तन् निरूपितं। पुनः विभावस्य यो द्वौ भेदौ स्तः आलम्बन विभावः उद्दीपन विभावश्च तयोः आलम्बन उद्दीपनयोः स्वरूपम् उदाहरणं च अत्र प्रतिपादितम्। विभाव स्वरूप निरूपणानन्तरं भरतमुनिना नाट्यशास्त्रस्य सप्तमाध्याये अनुभावस्य स्वरूपं प्रतिपादितम्। यतः विभावः कारणं भवति तु अनुभावः कार्यं भवति। कारणानन्तरं कार्यस्योत्पत्तिः इति नियमः। तद्वत् एव नाट्येष्वपि विभावानन्तरम् अनुभावाः प्रवर्तन्ते। तत्र अनुभावस्य स्वरूपमपि प्रतिपादितम्। अनुभावस्य भेदाः अपि भरतमुनिना निरूपिताः नाट्यशास्त्रस्य सप्तमे अध्याये। अनुभाव स्वरूप निरूपणानन्तरं विभावानुभावयोः लोक स्वभावानुगतत्वमपि प्रतिपादितं भरतमुनिना नाट्यशास्त्रस्य सप्तमे अध्याये। अर्थात यथा लोके विभावाः भवन्ति तद्वत् एव काव्येष्वपि नाट्येष्वपि विभावाः भवन्ति। पुनः यथा लोके अनुभावाः तद्वत् एव नाट्येष्वपि अनुभावाः भवन्ति। अतः तयोः विभावानुभावयोः लोक स्वभावानुगतत्वमपि तत्र निरूपितं भरतमुनिना। एतदनन्तरं भावभेदाः निरूपिताः। वस्तुतः इयं जिज्ञासा जायते यत् कतिधा भावाः सन्ति। प्रायशः अत्र मतैक्यं विद्यते यत् भावानां संख्या 49 भवति। तत्र 8 स्थायी भावाः सन्ति, 8 सात्विक भावाः सन्ति, पुनः 33 व्यभिचारिणः अर्थात व्यभिचारी भावाः सन्ति। इत्थम् आहत्य 49 भावाः भवन्ति। तत्र शान्तरसस्य स्थायी भाव संदर्भे यदि निर्वेदस्यपि संख्या युज्यते चेत् कदाचित् संख्या 50 भवेत्। परं निर्वेद भावः व्यभिचारी भावेषु पूर्वमेव गणितः। अतएव 49 भावाः इति तत्र प्रतिपादिताः भरतमुनिना नाट्यशास्त्रस्य सप्तमाध्याये। इत्थं पाठेऽस्मिन् नाट्यशास्त्रग्रन्थस्य वैशिष्ट्यं रसभावयोः सम्बन्धः भावस्वरूप विमर्शः विभावस्वरूप विमर्शः विभावस्य लक्षणं भेदाश्च अनुभावस्य स्वरूपं भेदाश्च व्यभिचारी भावस्य स्वरूपं भेदाश्च सात्विक भावस्य स्वरूपं भेदाश्च अथ च सर्वे भावाः अत्र
पाठेऽस्मिन् मया निरूपिताः। धन्यवादः। नमस्कारः।